श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनाथप्रमोदिनीं। श्रियं देवीमुपभ्ये श्रीरमां देवीं जुषतां। कां सौस्मितां हिरण्याप्राकारा माद्रां ज्वलन्तीं त्रिपतां तर्पयन्तीं। पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियाम्। चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीं शरणमहं प्रपद्ये। अलक्ष्मीर्मेणस्य तां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तवृक्षोऽथ बिल्वः। तस्य फलानि तपसा नुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमिद्धिं ददातु मे। चोत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम्। अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यभूष्टां करेशिणीं। ईश्वरीं सर्वभूतानां तमिहोपह्वये श्रियां। मनसः काममाकुतिं वाचः सत्यमसीमहि। पशूनां रूपमन्यस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि शम्भव कर्दमं। श्रियं वासय मे कूले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे। निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं। सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दास्वोषान् विन्देयं पुरुषानहम्। यः शुचिः प्रेतो भूत्वा जुह्यादाज्यमन्वहम्। सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीसूक्तं श्रीलक्ष्मी नारायण चरण अर्पणमस्तु। प्रेम से बोलिए लक्ष्मी नारायण भगवान की जय।